अव्ययम् विभक्ति इत्यादि सूत्र सेशा विचारहः इत्यम्शे पाठः प्रचलिष्यते अस्य पाठस्य मुख्यां अम्शां भवन्ति प्रस्तावना उपोद्धातः विभक्त्याद्यर्थे उदाहरण विचारहः समयः औरादि इत्यादी योगे अव्ययी भावः अभावः सूत्रोच्चारिते न अव्यये न समासां भावः सूत्रे सादृश्य ग्रहण प्रयोजन विचारः संप्रति समृद्धि इत्यनयोर् द्वयोः शब्दयोः अर्थभेदः अन्ते पाठस्य सारः इत्येते अंशाः अस्मिन् पाठे प्रमुखं वहन्ति अतीते पाठे गोस्त्रियोः बसरजनस्य इदं सूत्रार्थविचारः विहितः तत्र सूत्रे स्त्री शब्दे स्वरितत्वेन

अव्ययं विभक्ति इत्यादिसूत्रे वचनशब्दस्य कर्मसाधनत्वं विभक्तिशब्दः विभक्त्यर्थपरः इति निरूपणं समीपार्थकत्वेपि समया आरादित्यादिशब्दयोगे समासाभावः अत्यये अर्थे उदाहरणविचारः अर्थाभावः इत्यत्र अभाव इत्येव सिद्धे सति अर्थग्रहणप्रयोजनम् अर्थम् अर्थं, अर्थं प्रति इति वाक्यस्यापि साधुत्वम् साग्न्यधीते इत्यत्र अधीते इति पदस्य आवश्यकता एवमाद्याः अंशाः पाठेऽस्मिन् प्रस्तोष्यन्ते विभक्तित्यादेरिति विभक्तिशब्देन तदर्थो लक्ष्यते वचनशब्दः कर्मसाधनः प्रत्येकम् सम्बध्यते विभक्त्यादयश्च श्रुतत्वात् अव्ययस्यैव विशेषणानि तदाह विभक्त्यर्थादिष्विति अत्र सुबन्तेना इत्यस्य समर्थेना इति विशेषणम् अत एव तदुत्तरविभक्त्यर्थान्तर्भावेण एकार्थी भावः द्वितीया श्रित इत्यादौ समर्थेन सुबन्तेना इत्यस्य समर्थप्रकृतिकसुबन्तेनेत्यर्थः अत एव कष्टं श्रुतस्य इति परिदिष्टते विभक्त्या समासेऽपि उत्तरपदीयविभक्त्यर्थान्तर्भावेण न सः अत एव कष्टश्रुतस्य धर्मत्यादौ षष्ठी द्वितीयान्तम् समर्थम् इत्यर्थात् तदर्थान्तर्भावेण एकार्थीभावात् उक्तार्थत्वात् न द्वितीया इत्याहुः अत्र एतस्य पाठस्य आरम्भात् प्राक् किञ्चित् निवेद्यते वस्तुतः अव्ययं विभक्तित्यादिसूत्रार्थः इत्यादिसूत्रार्थः आदाव विचारितः अतीते पाठ एव विचारितः प्रागेव तर्हि पुनः इदानीं किमर्थम् इत्युक्ते तत्र अव्ययम् इति योगो विभज्यते इत्युक्त्वा अव्ययम् इति सूत्रार्थः वर्णितः पूर्वं तावदेव सम्प्रति विभक्ति समीप भावात्यया सम्प्रति इत्यादि यद्वर्तते तस्य विवरणं दीयते अति अस्माभिः पाठस्य शीर्षकमपि कथमुक्तम् इत्युक्ते अव्ययं विभक्ति इत्यादि सूत्रशेषविचारः इति आदौ किञ्चित् सूत्रार्थः सम्पन्नः योगविभागात् जाते सति अव्ययम् इत्यस्य सूत्रार्थस्य विचारः कृतः सम्प्रति विभक्ति इत्यादेः विचारः क्रियते भवतु इदानीं हरि ङि अधि अत्र लुगपेक्षया अन्तरङ्गत्वात् नकारस्य लुक् न इति प्रश्नः नाम अधिहरि इति विभक्त्यर्थे उदाहरणं कथं विग्रहः अलौकिकविग्रहः हरि ङि ಅಧಿ ಸಪ್ತಮ್ಯರ್ಥೆ ಖಿಲ ಅರಿ ಅಧಿತ್ರ ಕಾರ್ಯದೋತಿ ಕಂ ತತ್ ಕಾರ್ಯದಯಂಜ್ಞ ಪ್ರಾತಿಪದಯ ಸುಪೋಧಾತು ಪ್ರಾತಿಪೋ ಸೂತ್ರಣಿತಿ ಸಪ್ತಮ್ಯಾಪ್ನೋತಿ ಲಸಕ್ವತ ಸೂತ್ರಣಕಾರ್ಯ ಲುಗಿತಿ

ವಚನಸಾಮರ್ಥ್ಯಾ ಸಪ್ತಮೀ ಇಂಥ ನಿನ ಅಭಿತೆಪ್ಯಧಿಕಕರಣ ಅಶ್ನ ಕೂಕ್ ವಸ್ತುತ ಅಧೀತಿ ನಿ ಅಧಿಕ ಉಚ್ಯತೆ ನಿ ಅಭತೆಪ್ಯಧಿರಣೇ ತುನಃ ಸಪ್ತಮ್ಯ ಕಾ ಆವಶ್ಯಕಿಭಕ್ರ್ಥವಾಚಕ ಅವ್ಯಯ

తాదృశే స్థలే సమాస ప్రవర్తతే ప్రకృతే నృహస్ ఉపరి ఉపరీదయ విభక్ జాగృతే ఇదం సూత్రం కవర్తే విభక్ విభక్దయ అర్థ ప్రతీయంత ನಮ್ಮ ಅಸ್ಮಿ ಸ್ವೀಕ್ರಿಯೆಂಟೆರೆ ವಿಭಕ್ ಸಮೃ್ಯರ್ಥೇ ನಮ್ಮ ತತ್ ಅವ್ಯ ವಿಭಕ್ತಮೇ ಸ್ಯಾತ್ವ ಸಮೀಪ ತತ್ರ ಇದ ಸೂತ್ರ ಪ್ರವರ್ತತೆ ಉಪರಿ ಆದಯ ಶರ್ಥಮ ದಿಗ್ಶಕಾಲೇಷೇ ಅಹಸ್ಯೋಪರಿ समासः न प्रवर्तते इत्यपि समाधानम् एवं स्थिते उदाहरण किमपि किमस्ति अत्र अधिहरि भक्तिः नाम हर्यधिकरणिका भक्तिः इत्यर्थः अत्र प्रश्नः प्रतेरुरसमीपस्थात् इति समासान्तः अच् प्रत्ययः अनेन विधीयते यथा ओरसि इति प्रत्युरसम् स्थात् नाम ओरसि इति इत्यर्थे प्रत्युरसं सप्तम्यर्थमात्रे प्रतिः इति कौमुदी अतः विभक्त्यर्थे अव्ययभावश्चरितार्थः यावृते श्रूयता कुत्र चरितार्थः प्रत्युरसम् इत्यत्र अधिशब्दः शौण्डादिगणे पठितः इदानीं ಸ ಯತ್ಕು ಪ್ರಯೋಜನ ನೇತ ವಿಭಕ್ತೆ ಅವಿಭಾವವಿಧಾನಸಮರ್ಥ್ಯಾ ಅಧೀತ್ಯನ ಅಸಿ ಇ ವತವ್ಯ ಅವಿಭವಸಮ ಪ್ರತ್ಯುರುಷ್ತಮ್ಯರ್ಥಮಾತ್ರೀವಸರಿತ ಸಂತಿ ವಿಭಕ್ತೆ ಅವೀಭಾವಶರಿತೇತ ಅಧಿ ಶೌಂಡಾದೌ ಪಠಿತ್ ಅತ సప్తమీ తత్పురుష తుతో నా యక్షు సౌండ్ అక్షసౌండే అత్రమీతరుషు నా ఇ సమాధానోచ్యేయాథప్రధాన అధి త్ర పఠి త్ర ఆధేర్థ ప్రధానత అధి త్ర పఠితి హేతో నాత్ర దోష అనంతరం ಸಮಯ ಆರಾ ಇತ್ಯೇ ಅವೀಾವನ್ನ ಸಿದ್ಧಾಂತ ಪೂರ್ವ ವಿಧಾನಸಮರ್ಥ್ಯಾ ನಾವು ಅವೀಭಾವ ವಿಧಾನಸಮಥ್ಯಾತ ರಕ್ಷಸಾರೇ ರಕ್ಷ ಮಹಾವೈಯಕರಣೈನ ಪ್ರತೀಯ ತದನುಸಾರೇದ ವಸ್ತುತ ಮಧ್ಯಾಕ दूरार्थक आराच्छब्दयोगे पञ्चमी विधानस्य च चारितार्थ्यात् इदमयुक्तम् समया निकषा आराच्छब्दाः अधिकरणशक्तिप्रधानाः इति समीपमात्रवाचित्वाभावात् नैतैः समासः समीपे इति तेषाम् अर्थः अभक्षन्यायेन विभक्त्यर्थसमीपादिमात्रवृत्त्यव्ययस्यैव तेन समासात् उपशब्दस्तु तन्मात्रवाचि कृष्णसामीप्यवन्तः इति बोधात् इति बोध्यम् इति नागेशोपाध्याय अस्य आशयः कः समया ग्रामं निकषा लङ्काम् आराद्वनात् इत्यत्र तु नाव्ययी भावः अभितः परितः अन्यारादिति द्वितीया पञ्चम्योर्विधानसामर्थ्यात् इति कौमुदी

ಅನಾರಾತರ ದಿಕ್ಷಶಬ್ ಜಾಹೀಯುಕ್ ಸೂತ್ರೇಣ ಆರದ್ ವನಾತ್ಯ ಆರಿದ ಪಂಚಮ ವಿಭಕ್ತಿವಿಧಾನಸಾಮರ್ಥ್ಯಾತ್ ಅತ್ರಸ ನಾಸ್ತಿ ಪಚಮ್ಯೇ ಕೌಮದಿ ನಾಗೇಶಿತ ಮತಮದ ರಕ್ಷ ಮಹಾವೈ್ಯಾಕರಣಶ್ರಿತ್ ಇದಕ್ತ ವಸ್ತುತಸ್ತು

मीप्यम् इत्यर्थे वर्तते मध्ये इत्यर्थोऽपि वर्तते अस्माभिः किमुक्तं यत्र समीपे एव अर्थे यदव्ययं तत्रैव इति सम्प्रति मध्यार्थकोऽपि अमितहेतोः तत्र, मध्यार्थ तत्र अविभासमासा नास्ति तत्र द्वितीयाभक्तिविधानाय अभितःपरितः समयानिक्षाः प्रतियोगीपि इति चरितार्थमेव भवति सामर्थ्यादि वक्तुं न शक्यते एवम् आराद्दूरसमीपयोः इत्यमरकोषः आराच्छब्दः समीपे एव अर्थे नास्ति दूरम् इत्यर्थेपि वर्तते अतः दूरे अर्थे पञ्चविभक्त्यर्थम् आरादित्यत्र तच्चरितार्थम् आर् नाम अन्य आराद्यसूत्रे आराच्छब्दस्य उच्चारणं सार्थकमेव अतः सामर्थ्यात् नाव्ययीभावः इति कथनं ವಸ್ತು ದೀಕ್ಷಿತಮಹಾಶಯ ಕಥನ ಇದು ರಕ್ಷಿತಸನು ಇದು ಪೂರ್ವಕ್ತೀಪತ್ರಕ್ಯ ಭೋ ತೀತ್ಯ ಸೂತ್ರಕಾರಣ ನೋಕ್ತ ವಿಭಕ್ತಿ ಸಮೀಪಸಮೃದ್ಧ ಸಮೀಪಸ್ಲ ಇದೆ ಭೋ ಅಭಕ್ಷ इत्येवमाद्याः शब्दाः लोके श्रूयन्ते अभक्षः इत्युक्ते अपः एव भक्षयति इति अभक्षः वायुमेव भक्षयति इति वायुभक्षः हा। वस्तुतः अत्र एव शब्दः नास्ति एव शब्द अभावेपि तत्पदमहिम्ना अवधारणार्थः तत्र गम्यते तद्वत् अस्मिन्नपि सूत्रे अवीभक्तिसमीपि सूत्रे సమీప ఇవర్తూ సామీపే అదవ్యయం త్రమాసం ఉపకృష్ణం ఇతరు దోష నాస్ ఉపా ఇ అవ్యయం సమీపమాత్ర అత్యవసమాస ప్రవర్త ప్రవర్త సమయ నికష ఆరాత్ ಇದು ಉಪಕೃಷ್ಣ ಶುದ್ಧತೆಯ ಸಮೀಪ ಮಾತ್ರ ಹೇತು ತತ್ರಸ ಬಹುತಿಯವೃಷ್ಟೀಪ್ಯವಂತ ಗೋಪಿ ಬೋಧ ಅೇಖರಕಾರಾ ಸುಮ್ರಂ ಮದ್ರಾಂ ಸಮೃದ್ಧಿ ಸುಮದ್ರೀ ವಚನಗ್ರಹಣ ಸಮೃದ್ಧಿ ವಚಕ್ಯಾವ सुमद्राः इत्यादौ तु सुशब्दः द्योतकः समृद्धाः मद्राः इति बोधात् इति नायम् अव्ययीभावः निपातानाम् वाचकत्वम् द्योतकत्वम् च इति अत्रैव भाष्ये स्पष्टम् उपदशादौ उपस्य समीपवर्तिपदार्थबोधकत्वेन समीपमात्रबोधकत्वाभावात् नाव्ययीभावः विगतेति विगता रुद्धिः वृयुद्धिः इति यथा दुर्यवनं रुद्धेरभावः इति यावत् अर्थाभावशब्देन अर्थाभावेति अर्थाभावशब्देन समस्यमानपदार्थाभावस्यैव ग्रहणात् अत्र तेन न सिद्धिः अत्र प्रश्नः कः इत्युक्ते वृद्धिग्रहणं मास्तु वृद्धिर्नाम किं वृद्धेः अभावः अग्रे अत्रैव सूत्रे वर्तते अर्थाभाव इति तेनैव सिद्ध्यति किल इत्युक्ते न कुतः अर्थाभावशब्देन समस्यमानपदार्थाभावस्यैव ग्रहणात् अत्र तेन न अग्रे विवरणं दास्यते तद्ध्वनयन् आह मक्षिकाणाम् अभावः निर्मक्षिकम् इत्यादि अर्थाभावशब्देन उत्तरपदार्थाभावस्यैव ग्रहणं व्याख्यानात् नया तु नायं समासः अर्थाभावशब्दे नयः उपादानेन अव्ययेन एतत् समासा प्राप्तेः तच्च नञ्सूत्रे उपपादयिष्यते इति मूलं शेखरकारान् पङ्क्तयः विवरणं दीयते मद्राणां समृद्धि सुमद्रं वचनग्रहणेन समृद्ध्यादिवाचकत्वे एव समासः पूर्वमुक्तं सुमुद्राः इति प्रयोगः वर्तते तत् कथं

ద్యోతకొయం శబ్ద అత అసో నాస్తి సమృద్ధ్యాదివాచకం యవ్యయం వాచకం సమృద్ధ్యార్థవాచకం యదవ్యయం తదే సుమంత సహ సమస్య సమృద్ధ్యా ద్యోతకం అవ్యయం త్రో సమాసో నాస్తిపా వాచక్యోతక శాస్త్రసమ్మత అం నామ సుమద్రామ్రం ఇహ కస్మాతి సుమద్రా सुमगधा सच्छात्व यहाँ मद्राण समेम्रप्टम अंगीक्रीय सुमुद्रा अंगी थे सुमगधा शूयते सच्छा शूयते अमृद्यर्थ एव तरी क्यूयते चेत समौ साल्ये चृति सम्यनों अथवा साकल्ये अर्थे वैभासा प्राप्न इक्षेप सधान उक्त नैष दोष इह कश्चित् पूर्वपदार्थप्रधानः कश्चित् उत्तरपदार्थप्रधानः न च अत्र पूर्वपदार्थप्राधान्यं वर्तते सुमद्राः सुमगधाः इत्यादिषु किं जातं पूर्वपदार्थप्राधान्यं यत्र वर्तते तत्रैव समासः सुमद्रे यथा सुमद्रं सुमुद्राः सुमगधः इत्यत्र किं जातम् उत्तरपदार्थप्रधानः अतः यत्र पूर्वपदार्थप्राधान्यं गम्यते ತತ್ರ ಸುಮುದ್ರಿತ್ರ ಸುಮ್ರಾ ಸುಮಗಾ ಇರೋ ಉತ್ತರ ಪದಾರ್ಥಪ್ರಧಾನಗಮ್ಯ ಹೇತು ನ ವೈಭವಸತ ವೈಭಾವಸಕ್ಷಣಂತ್ಯುಕ್ವಪದಾಧಾನೋ ಅಯ್ಯ ಭಾವ ಅದು ಉದಾಹರಣು ಸುಮುದ್ರ ಸುಮಗ ಸಚ್ಛಾತ್ರ ಇದು ಉತ್ತರ ಪದಾರ್ಥಪ್ರಾಧಾನ ವರ್ತ ಹೇತು ನೈಭವಸ್ಯ ಉಪಸ್ಯ समीपवर्तिवाचकत्वेन नायं समासः इति अनन्तरं कौमुद्यां वृयुद्धिः इति पदं स्वीकृत्य विगता वृद्धिः वृयुद्धिः यवनानां वृयुद्धिः दुर्यवनम् अर्थाभावे निर्मक्षिकम् इत्यत्र इव नात्र सिद्धिः भोः इदानीं मक्षिकाणाम् अभावः निर्मक्षिकं यथा तत्र अर्थाभावे अर्थे यथा अवीभवसमासः एवं यवनानां वृद्धिः नाम कोऽर्थः अभावः विगतार्थेण अभावः तेनैव सिद्ध्यति किल अर्थाभावः इत्यनेन सिद्ध्यति पुनः अत्र वृद्धिग्रहणं किमर्थम् इति चेत् भोः निर्मक्षिकम् इत्यत्र यथा अर्थाभावे अर्थे अवीभावसमासः तद्रीत्या दुर्यवनमित्यत्र न सिद्ध्यति कुतः इत्युक्ते अर्थाभावः इति अंशमाश्रित्य कुत्र विभासमासे इत्युक्ते येन समस्यते तदीय अर्थाभावे सः प्रकृते यवनानाम् अभावः तथा न किन्तु तद्वृद्धेः अत्र दुर्यवर्णं किं यवनानाम् अभावः इति नास्ति किन्तु यवनानां वृद्धेः अभावः अर्थाभावः इत्यर्थे अविभाषमासः कुत्र भवति इति चेत् मक्षिकाणाम् अभावः येन समसते तदीयार्थाभावे सः अर्थाभावशब्देन उत्तरपदार्थाभावस्यैव तत्र ग्रहणम् अनन्तरम् अर्थग्रहणेन तत्रापि केवलम् अभाव इत्ये सिद्धे सति अर्थग्रहणेन अयमर्थो लभ्यते समस्यमानपदजन्यप्रतीतिविशेषविरोधिन एव अभावस्य तत्र ग्रहणम् अतः तत्र निर्मक्षिकम् इत्यादिषु स्थलेष्वेव प्रवर्तते अर्थाभावे अर्थे

येन समस्यते तदीयार्थाभावे सः इति घटः पटो नैतत् तद्रीत्या अर्थः नास्ति अनन्तरम् अर्थग्रहणेन ना प्रतियोगिभूतः यः बहिर्विद्यमानो अर्थः तत्र अयं तेन निर् इत्यनेन शशशृङ्गजादिशब्दानां न समासः यथा मक्षिकाणाम् अभवः निर्मक्षिक इति जातं तद्रीत्या शृङ्गस्य अभावः निः निःशृङ्गमित्यत्र तु न भवति कुतः प्रतियोगिभूतः यः बहिर्विद्यमानः अर्थः इत्युक्ते शशशृङ्गम् इति बहिर्विद्यमानपदार्थः कुत्रापि नास्ति इति हेतो तत्र नायं समासः अनन्तरम् अत्यये अर्थे उदाहरणम् इदानीं विचार अत एव अत्ययग्रहणं चरितार्थं तदुदाहरणं निर्हिमं निःशीतम् इति वृत्त्युक्तमेव युक्तम् अतः तदर्थत्वा अभावात् अतिहिमम् इत्युक्ते ತದತಿಶಯ ಪ್ರತೀತೆ ಅತ್ಯಯಶ ಅತೆ ಸೂತ್ರಗೃಹೀತವ್ಯ ಯಾಚ ಇಿಕ್ ನಾಗೇಶ ಪಂಕ್ತ ಅತ ಎ ಧ್ವಂಸಸಿ ತಾದೃಶ್ರತರಣದೇ ಅತ್ಯಯ್ರಹಣ ಚರಿತಮ अभावे एव अर्थे सिद्धे सति वृद्धिग्रहणं किमर्थम् इति प्रश्नः कृतः समाधानमुक्तं तद्रीत्या पुनः प्रश्नः अभावे अर्थे एव सिद्धे अत्ययो नाम ध्वंसः ध्वंसो नाम अभावे कश्चन विशेषः तर्हि अभावे इत्यनेन सिद्ध्यति किल पुनः किमर्थः अत्यग्रहणम् इत्युक्ते तत्र समाधानमुक्तं किमुक्तं ध्वंसस्यापि तादृशप्रतियोगिसमानाधिकरणत्वाभावादेव इति अत्र अत्ययः नाम ध्वंसः नाम अतिक्रमः यथा अतीतानि हिमानि निर्हिमम् इति उदाहरणं दातव्यम् अर्थाभावः अत्ययः कः भेदः इत्युक्ते जागृतिकश्रीताम् अर्थाभावो नाम क्वचिद्देशे सर्वदैव वस्तुभावः सर्वदापि यथा निर्मक्षिकं मक्षिकाणाभावः इत्युक्ते कस्मिंश्चित् प्रदेशविशेषे न कदापि मक्षिकाः भवन्ति चेत् अत्ययो नाम न तथा पूर्वं मक्षिकाः आसन् अनन्तरं तेषां नाशः जातः अत्ययनम् उत्पत्ति अभावः निर्हिमम् अतः यथा निर्हिमम् इत्यत्र पूर्वं हिममासीत् इदानीं नास्ति अतः अतिहिमम् इति तु अत्र उदाहरणं न वक्तव्यं निर्हिमम् इत्येव वक्तव्यं कुतः अतिहिमम् इत्यनेन ಹಿಮಸ್ಯ ಅತಿಶಯ ಇರ್ಥವೇವ ಬು್ಧ ನೋ ಹಿಮಸ್ ಅಭಾವ ಇಷ್ಟ ಅತೆ ಸೂತ್ರೋಚ್ಚ ಅತ್ಯಯ ವಿಭಕ್ತಿ ಸಮೀಪಸಮೃದ್ಧಿ ಪ್ರಯು್ದಿ ಅರ್ಥಭಾವ ಅತ್ಯಯ ವರ್ತದೆ ಅತ ಸೂತ್ರೋಚ್ಚರಿನ ಅವ್ಯಸ ಇದು పూర్వమాగత అగ్రేవ సమాగమిష్యత అతిహిమం సూత్రోారితం ఉదాహరణమత్ర అతితిహేతో ఇదముదాహరణేయం నిర్హిమం దాతవ్యం అనంతరం సూత్రోారిన అవి భావన సమాసాభావ ఇత పూర్వముక్తం యథా నిద్రా సంప్రతిజ్యతినిద్రుదాహరణం దాంట్లో సంప్రతి నయుజ్యతే నుజ్య ప్రతీకమాదాయ నాగేషస్ వ్యాఖ్యానం वृत्तौ वु युजिक्रियान्तर्भावेणैव एकार्थी भावः अतिनिद्राम सम्प्रति न युज्यते वृत्तौ नाम, नाम अतिनिद्रमित्यत्र युजिक्रियान्तर्भावेणैव एकार्थीभावः तर्हि अतिनिद्रमासीत् इत्यादौ तथा व्यवहारविषये अतिनिद्राशब्दस्य लक्षणा इति बोध्यम् अग्रे विवरणं दीयते शब्दप्रादुर्भावेत्यस्य शब्दविषयकप्रकाशार्थेन अव्ययेन समास इत्यर्थः भाष्यप्रयोगे इति नाम ततः पश्च पश्चाच्छब्देन तु नायं समासः ततः पश्चात् स्रंस्यते ध्वंस्यते च इति भाष्यप्रयोगात् इति अचः परस्मिन् सूत्रे अयं प्रयोगः इदमेव नागेशोपादेशवैशिष्ट्यं यत्र कुत्रापि यत्किमपि वाक्यं ಭಾಷ್ಯೆ ವರ್ತದೆ ಇುಕ್ಟತಿ ಭಾಷ್ಯ ಪ್ರದರ್ಶಯ ತ ಪಶ್ಚಾತ್್ರಂಸ್ಯತೆ ಧ್ವಂಸತೆ ಭಾಷ್ಯ ಪ್ರಯೋಗ ಇ ದೀಕ್ಷಿತಮಾಶಯನು ಉಂಟು ಕೂತ್ರ ಭಾಷ್ಯೆ ಇದೆ ಚೇದ ಅಜಃಪರಸೂತ್ರೇ ಅಯಂ ಪ್ರಯೋಗ ಎೂತ್ರೇ ತೋಧಕ ಪದಘಟಕತೆಯ ಗೃಹೀತ ಅವ್ಯಯೇ ತತ್ತದರ್ಥಕೇನ ನಾವು ಸಾಮಸ ಇದೆ ಅತವ ಯಥ್ಯೆ ಸೂತ್ರೇ सादृश्यसम्पत्ति भा। इति प्राप्नोति इति भाष्ये उक्तं यथा शब्देन तु भवत्येव उत्तरसूत्रारम्भात् इति भावः अत्र नागेशोपाध्यायस्य पङ्क्तिना विवरणम् असम्प्रत्यर्थे उदाहरणम् अतिनिद्रं निद्रा सम्प्रदा नियुज्यते इत्यर्थः वर्णितः अत्र युज्यते इत्यत्र युजसमाधौ इति अकर्मकोऽयं धातुः नाम निद्राकर्तृकवर्तमानयुक्

अनन्तरं शब्दप्रादुर्भावे उदाहरणम् इति हरि हरि इति शब्दः नाम इति हरि इत्यत्र हरिशब्दः शब्दस्वरूपपरः शब्द इति हि प्रकाशे अर्थे शब्दविषयप्रकाशार्थेन अव्ययेन शब्द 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 इति न हरिशब्दस्य समासनम हरिशब्दप्रकाशः हरिशब्दस्य नव सर्वत्रापि हरि इति श्रूयते इत्यर्थः पश्चादर्थे अनुविष्णु ಪಶ್ಚಾಚಬ್ ನಾವು ಸಸಃಪರಸ್ ಸೂತ್ರೇ ತತಃಪಶಾ ಸ್ರಂಸತಿ ಭಾಷ್ಯ ಪ್ರಯೋಗ ಸ್ಪಷ್ಟ ಇದು ನಾಗೇಶ ಉಷ್ಯ ಪ್ರಯೋಗಣಾ ಸ್ರಂಸತಿ ಸೂತ್ರೋಪಾತ್ನ ಅವ್ಯನ ನಾವು ಸಭ್ಯತೆ ತರ್ಹಿ ಯಥ ಪೂರ್ವ ಇತಂ ಇಥಳ ಕಥಂ

ದ್ಯೋತಿತತ್ವಾ ಹೈವರ್ಟ್ ಸೂತ್ರೇ ಕೈಯಟ ಪ್ರತಿ ತತ್ವ ಯೋಗ್ಯತೀಪ್ಸರ್ಥ ಸಾಧ್ಯಾನ್ ಯಥಾರ್ಥ ಅನುಪನು ಯೋಗ್ಯ ಅರ್ಥಂ ಅರ್ಥಂ ಪ್ರತಿ ಪ್ರತ್ಯರ್ಥ ಪ್ರತಿಶಸ್ ವೀಪ್ಸಂ ಕರ್ಮ ಪ್ರವಚನ ವಿಧಾನಸಮ್ಯಾತ್ಭಂ ವಾಕ್ಯಮೀಕೀ ಅಯಮ ಅಶ್ನ ಎಹಿತ ಸಸ ನಿತ್ಯ ಅನೇಕ ಸೂತ್ರೇ ಸೀಯ ಭಕ್ತನ ಯಸ ನಿತ್ಯ ಪ್ರತ್ಯಂ ಇವ ಸ್ಯಾತ್ ಕಮ್ಮ ಅರ್ಥಂ ಅರ್ಥಂ ಪ್ರತಿ ಸಧಾನಂ ಲಕ್ಷಣೇತ್ಥೂತೀಪ್ಸು ಪ್ರತಿಪತ್ರೇ ವೀಪ್ಸೆ ಪ್ರತೆ ಕರ್ಮ ಪ್ರವಚನೆ ಸಂಜ್ಞಾಸ್ತಿ ಹೇತು ಕರ್ಮ ಪ್ರವಚನೀಯ ಸೂತ್ರೇನುಸಾರಿತಾಭಕ್ತ ಅರ್ಥಮರ್ಥಂ ಪ್ರತಿ ಅತ್ಯಂ ಸಾಧ್ವ ಇಂತ

गति संज्ञा सा प्राप्न चेहद साध्यर्म प्रवचन संज्ञा अतः कर्म प्रवचन उपसर्ग बाधित त्रस्थानी उपसर्गासुन इधना शवती अतः तत्सधानयुज तरी कथम द्वितीयाघटित वक्यम कर्थम अर्थम प्रति चेतूत्रे भाष्ये स्वूपाणकशेष सूत्रे भाष्ये अर्थम् अर्थं प्रतिप्रत्यर्थम् इति भाष्यकारैः प्रयोगः कृतः अतः तत् प्रमाणतया अत्र प्रवाक्यं भवति हैवर्ड् सूत्रभाष्यस्थकैयटोपि अत्र मानम् अत्र भाष्यं हैवर्ड् भाष्ये अदर्थकास्तु वर्णाः प्रतिवर्णम् अर्थानुपलब्धेः किमिदं प्रतिवर्णमिति वर्णं वर्णं प्रतिपतिवर्णम् इति हैवर्ड् भाष्यम् अत्र

परिधिष्ठितभक्त्या समासम् अभिप्रेत्याः ज्येष्ठस्य आनुपूर्व्येण इति आनुपूर्व्यं नाम क्रमः पूर्वं क्रमेण इत्यनुपूर्वम् इति सूत्रगृहीताव्ययेनापि अनुना समासः पूर्वं किमुक्तं सूत्रगृहीतेन अव्ययेन समासो न भव अवयभावसमासो न भवति इति अत्र तु सूत्रगृहीतेनाप्यनुना समासः भवति इति कुतः एतस्मात् सूत्रप्रयोगात् युगपच्छब्देन तु न समासा सूत्रगृहीतत्त्वात् उभयत्रापि स्वार्थे षञ् नाम यौगपद्यम् आनुपोर्व्यम् इत्यत्र आनुपूर्वी एव आनुपोर्व्यम् युगपदेव यौगपद्यम् इति तध्वनयन्नाह चक्रेण युगपदिति गुणभूते इति व्याख्यानात् सादृश्येति स्वार्थे शञ् इति भावः अत्र नागेशाशयः शक्तिम् अनतिक्रम्य यथा शक्ति हरेः सादृश्यं स हरि वक्ष्यमाणेन सहस्य सहा इति कौमुदी शक्तिम् शक्ति जातम् अनन्तरं सादृश्य अर्थे हरेः सादृश्यं सहरि अत्र सहरि इत्यत्र सः इति शब्दः वक्ष्यमाणेन सहस्य सहा इति सहा। कौमुदी अत्र <Developing noise> पदार्थ अनतिवृत्तौ यथा शब्दः शक्तिम् अनतिक्रम्य पदार्थ अनतिवृत्तौ पदं शक्ति इति पदं तदर्थः शक्तिः तस्याः अनतिवृत्तिः नाम अनतिक्रमः यथा शक्तिकरोति नाम शक्त्यनतिक्रमेण करोति इत्यर्थः अनन्तरं सादृश्ये अर्थे सहरि सादृश्यन्नाम किं तुल्यता हरि टा सह सहरि इत्यत्र अनेन सूत्रेण समासः सादृश्ये अर्थे प्रायसं अस् वक्ष्यमाणेन इत्युक्ते अव्ययीभावे च काले इति सूत्रेण सहस्य स्थाने स इत्यादेशः भवति ಯಥ ಅೃಷ್ಟಾಂತ ಪೂರ್ಕೆ ವೈಚಿತ್ರ್ಯಾ ಅಂತವ್ಯೆ ಅಗ್ರೆ ಕಥೆ ವೈಚಿತ್ರ್ಯ ಕಥಂತ್ಯುಕ್ ಅಷ್ಟನ ಆವಿಭಕ್ತ ರೋಹಲಿ ಹಳಿ ಅಪಕರ್ಷ ಯಥ ವಸ್ತು ರೋಹಲಿ ಸೂತ್ರ ಉಕ್ತ ಅನಂತರ ಅಷ್ಟನಾಭಕ್ತು ಶಕ್ಯೆ ತಗವತ ಪಾಣಿನ ಆದೌ ಅಷ್ಟನಾಭಕ್ತ ತನಂತರೋಹಲಿ

సాదృశ్య సాదృశ్యవత ప్రాధాన్యమత్ర జావృతి లోక్యత సఖీ సాదృశ్య ప్రాధాన్యం నాస్ సాదృశ్యవత అవ్యయార్థ అప్రాధాన్యాది సమాసో న్యా అత ఇదం అనంతరం సంపత్తి సమృద్ధ్యో అర్థభేదే నా స్థూలత పశామ సమానాథత్వం ప్రతిత్య నైవ నై అర్థభేదా కథం సంపత్తి సంపత్తిసమృ పరయాయత్వశ్యా వృద్ధేరితి ధనధాన్యాదరి అనుూప యోగ్య ఆత్మన సమస్యమానోత్తరపదస్ భావ ప్రవృత్తినిమిత్తం క్షత్రి సంపత్తి సత్రమి క్షత్రియాణం యోగ్యం క్షాత్రమిర్థ అనంతరం సాకల్యర్థే తృణమీతి సాకల్యబోధకావ్యయన సమాస ಸಾಮಸ್ಯ ನಿತ್ಯ ಅಶ್ವದ ವಿಗ್ರಹೋ ದರ್ಶಿ ತೃಣ ಟ ಸಹ ಇಲೌಕಿಕೆ ಅಪರಿತ್ಯಜ್ಯ ನಮ್ಮ ತೃಣಮುಕ್ ಪರಾವರಿಯೋ ಚೆ ಸೂತ್ರಣ ಕ್ವಾ ತೋಸ್ ಬೌದ್ಧ ನತ್ವೇತಿ ತೃಣೇನ ಸಹ ಭುಕ್ತಿ ಬೋಧ ಬೋಧೋತ್ತರ ಯೃಣಿ ಭಕ್ಷೇತ ಸ ಕಥಂ ಅನ್ಯತ್ ಪರಿತ್ಯಜೇತ ಪ್ರತೀತೆ ಪಶ್ಯಂತ ಲೌಕಿನ್ಯೋಯ यस्तृणानि भक्षयेत् सः कथम् अन्यत् परित्यजेत् इति प्रतीतेः सकलं भोज्यम् अत्ति इत्यत्रैव तात्पर्यं न तु तृणमत्ति इत्यत्र अनन्तरं साग्निधीते इत्यत्र अधीते इत्यस्य आवश्यकता अग्निग्रन्थपर्यन्तम् इति बहुरिहौ द्वितीयान्तं ग्रन्थः अन्यपदार्थः अधीते इत्यस्य तु न समासे अन्तर्भावः मानाभावात् अन्त्यत्वम् ಸಾಹಿತ್ಯ ಸಹ ಅಂತ್ಯಾಗ್ರಂಥಸೋಧ ಅಗ್ನಿಟ ಸಹ ಇಲೌಕಿಕೀತೆ ಪ್ರಸಂಗ ವೈಕಲ್ಪ ಶೇಖರಗ್ರಂಥ ವಿವರಣ ಪರ್ಯಂತಶ ಅಂತ್ಯಾ ಅಗ್ನಿಗ್ರಂಥ ಪ್ಯಂತಂ ಪರ್ಯಂತು ಅಂತ್ಯ ಅಗ್ನಿಗ್ರಂಥ ಪರ್ಯಂತ ನಮ್ಮ ಅಂತ್ಯ ಯೆ ಅಗ್ನಗ್ರಂಥಪರ್ಯಂತ ವಿಗ್ರಹೇ ನಮ್ಮ ಅಗ್ನಿಗ್ರಂಥಪ್ಯಂತ ಅಧೀತೆ ಅಥ ವಿಗ್ರಹವಾಕ್ಯೆ ಅಧೀತೆ ಇಷ್ಟ್ರಿಯ ಹೇತ ಅಧ್ಯಯನಕ್ರಿಯ ಸೇ ಅಂತರ್ಭೂತ ಇತ್ತು ನುಕ್ ಕೇವಲ ಅಗ್ನಿಗ್ರಂಥಪರ್ಯಂತ ಸೇವ ಅರ್ಥ ಸಾತ್ರ ವರ್ತದೆ

अत्यये अर्थे उदाहरणविचारः नाम दीक्षितोक्तम् उदाहरणं न समीचीनम् इति अर्थाभाव इत्यत्र अर्थग्रहणप्रयोजनम् अर्थम् अर्थं, अर्थं, अर्थं प्रति इति वाक्यस्य साधुत्वं साग्न्यधीत इत्यत्र अधीत इति पदस्य आवश्यकता इत्येवमाद्याः अंशाः अत्र विस्तरेण महता विचारिताः इति शम्